नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। एवं मे सुतं एकं समयं भगवा सावत्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे। अतखो अन्यतरा देवता अभिक्खन्ताय रत्या अभिक्खन्तवन्ना केवलकप्पं चेतवनं ओभासेत्वा येन भगवा तेनुपसङ्कमि। उपसङ्कमित्वा भगवन्तम् अभिवादित्वा एकमन्तम् अट्ठासि। एकमन्तं तिताकोसा देवता भगवन्तं गाथाय अजभासि। बहुदेवा मनुष्या च मङ्गलानि अचिन्तयन् आकङ्कमाना सत्तानं ब्रूहि मङ्गलमुत्तमम्। असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमम्। पतिरूपदेशवासो च पुब्बे च गतपुण्यता आत्मसम्माफनिधि च एतं मङ्गलमुत्तमम्। बाहुसज्जं च सिपं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम्। माता पितु उपट्ठानं पुत्रदारस्य सङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम्। दानं च धम्मचर्या च ज्ञातकानं च सङ्गहो अनवज्जानि खम्मानि एतं मङ्गलमुत्तमम्। आरति विरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमम्। गारवो च निवातो च सन्तुष्टि च कथन्युता कालेन धम्मश्रवणम् एतं मङ्गलमुत्तमम्। कन्ति च सोवचस्सता समनानं च दर्शनं कालेन धम्मसाकच्चा एतं मङ्गलमुत्तमम्। तपो च ब्रह्मचर्या च आर्यसज्जानदर्शनं निब्बानसच्चिक्रिया च एतं मङ्गलमुत्तमम्। पुट्टस्य लोकधम्मेः चित्तं यस्य न कम्पति अशोकं विरजं केमं एतं मङ्गलमुत्तमम्। एतादृशानि खत्वान सबद्धमपराजिता सबद्धसत्यं गच्छन्ति तं तेषां मङ्गलमुत्तमन्ति। एतेन सच्चवज्रेण होतु ते जयमङ्गलम्। यानि भूतानि समागतानि भूमानि वाया निव अन्तरिक्षे
सर्वेव भूता सुमना भवन्तु अतोऽपि सक्कच्च शृण्वन्तु भासितं तस्मा हि भूतानि समेत सभ्ये मित्तं करोत मनुष्यापजाय दिवाचरतो च हरन्ति ये बलिं तस्मा हि निरक्षत अपमत्ता यं किञ्चिवित्तं इदवाहुरं वा सज्ञेषु वायं रत्नं पनीतं ननु समं अत्ति तथागतेन इदम्पि बुद्धेरत्नं पनीतं एतेन सच्चेन सुवत्ति होतु कयं विरागम् अमृतं पनीतं यदज्जगासख्यमुनिः समाहितो न तेन धम्मेन समत्ति किञ्चि इदम्पि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु यं बुद्धसेट्टो परिवन्नयि शुचिं समाधिमानन्तरिकन्यमाहु समाधिना तेन समो न विज्जति इदम्पि धम्मे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु ये पुग्गला 800 चत्तारि एतानि युगानि हन्ति ते दक्षिणेया सुगतस्य सावका एतेषु दिनानि महाफलानि इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु ये सुपयुक्ता मनसा दल्हेन निक्कामिनो गौतमशासनं हि ते पत्तिपत्ता अमतं विगैः लब्धा मुधा निभृतिं भुञ्जमाना इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु यतिन्दकीलो पटविंसितोऽस्या चतुर्भिवाते असम्पकम्प्यो तथूपमं सपुरिसं वदामि यो अर्यसच्चानि अवेच्च पश्यति इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु ये अर्यसच्चानि विभावयन्ति गम्भीरपण्येन सुदेशितानि किञ्चापि ते हन्ति भुसप्पमत्ता न ते भवम् अट्ठमम् आदियन्ति इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु सहावस्सदस्सन सम्पदाय तयस्सु धम्मा चहिता भवन्ति सक्काय दिट्ठि विचिकित्सितं च शीलबतं वापि यदत्ति किञ्चि चतुःपाये हि च विप्पमुत्तो चछाभिठानानि अभपोकातुम् इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवत्ति होतु किञ्चापि शोकं मं करोति पापकं कायेन वाचा उदचेतसा वा
अभभ्भो सोतस्य पटिच्चादाय अभप्पतादिट्टपदस्य बुद्धा इदम्पि सङ्घे रत्नं पनीतम् एतेन सच्चेन सुवत्ति होतु वनप्पगुम्बे यथा पुस्सितग्गे गिम्हानमासे पटमस्मिन् गिम्हे ततूपमं धम्मवरं अदेशै निब्बानगामिं परमं हिताय इदम्पि बुद्धे रत्नं पनीतम् एतेन सच्चेन सुवत्ति होतु वरो वरन्यो वरदो वराहरो अनुत्तरो धम्मवरं अदेशै इदम्पि बुद्धे रत्नं पनीतम् एतेन सच्चेन सुवत्ति होतु कीनं पुराणं नवन्नत्ति सम्भवं विरक्तचित्ता आयतिके भवस्मिन् ते कीनबीजा अविरुल्हिच्छन्दा निबन्धि धीरा यताय प्रदीपो इदम्पि सङ्घे रत्नं पनीतम् एतेन सच्चेन सुवत्ति होतु यानीधभूतानि समागतानि ब्रह्माणि वायान्निव अन्तरिक्षे तथागतं देवमनुष्यपूजितं बुद्धं नमस्सामि सुवत्ति होतु यानीधभूतानि समागतानि ब्रह्माणि वायान्निव अन्तरिक्षे तथागतं देवमनुष्यपूजितं धम्मं नमस्सामि सुवत्ति होतु यानीधभूतानि समागतानि ब्रह्माणि वायान्निव अन्तरिक्षे तथागतं देवमनुष्यपूजितं सङ्घं नमस्सामि सुवत्ति होतु एतेन सच्चवज्रेण सुत्थिते होतु सर्वदा एतेन सच्चवज्रेण सर्वरोगो विनश्यतु एतेन सच्चवज्रेण होतु ते जयमङ्गलम् करणीयमत्तकुशलेन यन्तं सन्तं पदम् अभिसमेच्छ सक्को उजूच सुजूच सुवचोच समुद्वनतिमानि सन्तुष्कोच शुभरोच अपकिचोच सल्लकवोत्ते शान्तीन्द्रियोच निपकोच अपगभो कुलेषु अननुगिद्धो न च कुतं समाचरे किञ्चियेन विन्यो परे उपवदेयु सुखिनो वाक्येमिनो हन्तु सब्बे सत्ता भवन्तु सुखितात्ता ये केचिपानभूतात्ति तसावा तावरावा अन्वशेषा दीगावाये महन्तावा मझिमारसकानुकतुला दिट्ठा वायेव अद्दिट्ठा ये च दूरे वसन्ति अविदूरे भूता वा सम्भवेसि वा सब्बे सत्ता भवन्तु सुखितात्ता न परो परं निकुब्बेत
नाति मन्येत कत्तचिनं कंची क्यारोसना पटिघसंज्ञा नान्यमन्यस्स दुःखमिच्छेय मातायतानियं पुत्रं आयुषा एकपुत्रमनुरक्ष्ये एवंपि सर्वभूतेषु मानसं भावये अपरिमाणम् मित्तं च सर्वलोकस्मिन् मानसं भावये अपरिमाणम् ऊर्ध्वम् अधो च तिर्यं च असंबाधम् अवेरम् असपत्तम् तिट्टं चरं निसिन्नो वा शयानो वा यावतस्य विगतमिद्धो एतं सतिं अदित्तेय ब्रह्ममेतं विहारम् इदमाहु तिट्टिं च अनुपगम्यशीलवा दर्शनेन सम्पन्नो कामेषु विनयगेदं नहि जातु गभसेयं पुनरेति